student scholars in association with Goa Headmasters Association. नमो नमः प्रिय छात्राः भवतां सर्वेषाम् अस्मिन् संस्कृतवर्गे हार्दं स्वागतम्। वयं सर्वे जानीमः यत् मनुष्यः एव न तु सर्वे अपि प्राणिनः अथवा जन्तवः सन्ति तेषां जीवनार्थं केचन आवश्यकाः घटकाः भवन्ति येन विना अथवा यैः विना ते जीवितुं न शक्नुवन्ति। भवन्तः यदि चिन्तयन्ति चेत् भवतां मनस्सु केचन अंशाः आगच्छन्ति एव, यथा तस्मिन् अस्ति एकम् अन्नं, वस्त्रं तथा च स्थातुं योग्यं स्थानं, तस्य कृते वयं गृहम् इति अपि वदामः। इतोपि यदि वयम् अग्रे चिन्तयामः चेत् तत्र प्राणवायुः अपि आवश्यकः अस्ति, तथा च अत्यन्तम् आवश्यकं नाम जलम् इति अपि एकः घटकः अस्ति, येन विना जलेन विना जीवनम् एव भवितुं न शक्नोति। तर्हि छात्राः वयम् इदानीं जलस्य उपरि आधारितः एव पाठः पठामः। तस्मात् पूर्वं वयं पश्यामः अत्र जलस्य कानि स्रोतांसि सन्ति। यदि वयं चिन्तयामः चेत् भवन्तः अत्र द्रष्टुं शक्नुवन्ति यत् कूपः, सागरः, निर्झरः, तडागः तथा च नदी एतादृशाः विविधाः घटकाः सन्ति, येभ्यः वयं जलं प्राप्तुं शक्नुमः। परन्तु चिन्तनीयः अंशः नाम अत्र यानि चित्राणि सन्ति तेषु जलं तु सर्वत्र मिलति। सम्यक् पातुं योग्यं जलं वयं कुतः प्राप्तुं शक्नुमः? सागरः अस्ति, जलं बहु अस्ति, परन्तु किं वयं सर्वं जलं पातुं शक्नुमः? न। वयं सर्वे जानीमः यत् पृथिव्यां 75% जलमस्ति इति सर्वे जानन्ति एव, परन्तु किं सर्वं जलं पातुं योग्यं? तर्हि न। किञ्चित् एव जलं पातुं योग्यमस्ति। तर्हि अत्र नदी इति अपि एकः घटकः, स्रोतः अस्ति, येभ्यः वयं जलं प्राप्तुं शक्नुमः। तर्हि अस्माकं यः पाठः अस्ति सः अस्ति अहं माण्डवी। चतुर्थः पाठः अहं माण्डवी। यदा अहं माण्डवी इति वाक्यम् अथवा एषः शब्दः अस्माकं कर्णपटले आगच्छति तदा अस्मिन् पाठे के अंशाः अभ्यासनीयाः सन्ति इति अपि एकः विषयः। तर्हि अत्र लिखितमस्ति ईकारान्तशब्दाः, नाम माण्डवी इति ईकारान्तशब्दः अस्ति। वयम् अस्मात् पूर्वं पठितवन्तः यत् स्त्रीलिङ्गशब्दाः सन्ति तेषु आकारान्तस्त्रीलिङ्गः शब्दः अस्ति, यथा बालिका, गायिका। इदानीम् अत्र लिखितमस्ति ईकारान्तशब्दाः, दीर्घ ईकारान्तशब्दाः, यतः ह्रस्व ईकारान्तशब्दाः अपि सन्ति। उदाहरणार्थं चेत् बुद्धिः, मतिः,
एतादृशाः शब्दाः सन्ति। परन्तु छात्राः अस्मिन् पाठे वयम् ईकारान्त शब्दान् पठामः। यथा तर्हि अत्र के अंशाः अभ्यासनीयाः चेत् प्रथमं भवन्तः द्रष्टुं शक्नुवन्ति यत् आत्मकथनात्मकवाक्यानां परिचयः अभ्यासः च तथा च अहम् इति प्रथमपुरुषस्य कर्तृपदरूपेण सर्वत्र प्रयोगः अस्मिन् पाठे अस्ति। यतः यदा आत्मकथनं वदामः चेत् स्वस्य विषये एव विचारं वदामः अथवा विचारान् वदामः। अतः अहम् इति कर्तृपदं स्वीकृत्य एव अस्माकं वाक्यानि भवन्ति। अतः पाठस्य नाम एव अस्ति अहं माण्डवी। अतः निश्चितरूपेण क्रियापदमस्ति अस्मि, अहं माण्डवी अस्मि। अनन्तरं कः अंशः अस्ति चेत् असक्रियापदेन सह अन्यक्रियापदानां प्रथमपुरुषस्य सर्वरूपाणां परिचयः आवश्यकः एव। मया अत्र अस क्रियापदं किमर्थं लिखितं चेत् अस्मिन् पाठे नाम अस्ति पाठस्य अहं माण्डवी। तत्र वयम् अस इति क्रियापदस्य एव उपयोगं कुर्मः अस्मि इति। परन्तु अस्माकं कृते अन्यानि अपि क्रियापदानि आवश्यकानि। यतः अहं पठामि, अहं गच्छामि, अहं लिखामि, अहं वदामि, अहं नयामि। एतादृशानि वाक्यानि यदि लेखनीयानि चेत् अस्माकं कृते अन्यक्रियापदानाम् अपि परिचयः आवश्यकः एव न तु अत्यावश्यकः अस्ति। अनन्तरमस्ति ईकारान्त स्त्रीलिङ्गशब्दानां परिचयः अभ्यासः च। केवलं परिचयः न आवश्यकः, अभ्यासः अपि आवश्यकः। यथा नदी, सरस्वती, लेखनी एतादृशाः शब्दाः। तर्हि वयम् आरम्भं कुर्मः। पाठः अस्ति अहं माण्डवी। वाक्यमस्ति छात्राः, अहं जनानां जीवनदायिनी अस्मि। माण्डवी स्वस्य विषये वदति, अतः सर्वत्र सा अहं, मया, मम, माम् एतादृशानां शब्दानाम् अत्र उल्लेखः भविष्यति। अहं जनानां जीवनदायिनी अस्मि। जीवनं ददाति, जीवनदायिनी। यया विना अस्माकं नाम गोमन्तकीयानां जीवनम् एव कल्पयितुं न शक्नुमः। अतः सा वदति अहं जनानां जीवनदायिनी, साक्षात् अहं जीवनम् एव ददामि। वयं सर्वे जानीमः यत् हिंदी भाषायां मध्ये उक्तिः अस्ति, जीवन ही जीवन है। जीवन शब्दस्य, जीवन इति शब्दस्य अर्थद्वयमस्ति। एकः अर्थः अस्ति जीवनं नाम अस्माकं यद् वयं यापयामः तत् जीवनम्। अन्यः अर्थः अस्ति जीवनं नाम जलं। तर्हि अस्मिन् पाठे सा वदति जीवनं नाम जलम् इति भवन्तः जानन्ति एव। भवन्तः सर्वे जानन्ति। किं जानन्ति चेत् जीवनं नाम जलम्। जीवनम् इति शब्दस्य अर्थः अस्मिन् पाठे स्वीकर्तव्यः, सः अस्ति जलम्। अत्र वयं माण्डव्याः चित्रं द्रष्टुं शक्नुमः। सर्वे गोमन्तकीयाः जनाः परिचिताः एव अस्ति अथवा परिचिताः एव सन्ति। यदा वयं पणजीनगरीम् आगच्छामः चेत् वयं माण्डव्याः पात्रं, माण्डव्याः प्रवाहः द्रष्टुं शक्नुमः। अहं नदी अस्मि। अहं का अस्मि? उत्तरमस्ति अहं नदी अस्मि। सरित्, तटिनी, गंगा, निम्नगा इत्यादीनि मम अन्यानि नामानि सन्ति। नदी इत्यस्य कृते समानार्थकशब्दाः, पर्यायशब्दाः सन्ति। सरित्, तटिनी, गंगा
निम्नगा च। अत्र बहवः चिन्तयन्ति यत् नदी इत्यस्य कृते पर्याय शब्दं लिखामः चेत् सरिता इति लिखामः वा, तर्हि सः शब्दः अयोग्यः, यतः अस्मिन् वर्षे भवन्तः सर्वे पठिष्यन्ति व्यञ्जनान्त शब्दाः। तर्हि अत्र अस्ति सरित्। यदि नदी इत्यस्य कृते पर्याय शब्दः लेखनीयः चेत् लेखनीयः सरित् इति, न तु सरिता। तर्हि एते शब्दाः सन्ति सरित्, तटिनी, गंगा, निम्नगा च। अत्र एकः सन्देहः भवितुं शक्नोति। गंगा इति तु नद्याः नाम अस्ति, तर्हि माण्डवी अपि गंगा कथं? तस्य अपि उत्तरमस्ति। गंगा इति नद्याः नाम अपि अस्ति, परन्तु नदी इत्यस्य कृते पर्याय शब्दः गंगा इति अपि अस्ति। अत्र वयं पर्याय शब्दान् अथवा विरुद्धार्थी शब्दान्, विलोम शब्दान् पश्यामः चेत् प्रथमवाक्ये अस्ति जनः नाम लोकः पर्याय शब्दः अस्ति, जीवनं विलोम पदमस्ति, मरणं, जलम इत्यस्य पर्याय शब्दः अस्ति उदकं, नीरं, तोयं, सलिलम। नदी इत्यस्य पर्याय शब्दः अत्र दत्ताः एव सरित्, तटिनी, गंगा, निम्नगा। प्रारंभे महानदी नाम मादई इति नाम्ना प्रसिद्धाहम् अग्रे मांडवी नाम्ना विख्याता अस्मि। अत्र संधियुक्त शब्दः अस्ति, एकः अस्ति प्रसिद्धा, अहं विख्याता अस्मि। संधि विच्छेदं कुरुत अत्र प्रश्नः आगच्छति। अतः सर्वदा यदा वयं पठामः तदा एतादृशः अभ्यासः आवश्यकः। सदैव संधि विच्छेदं कृत्वा एव वयं पठामः, तदा अस्माकं मनसि सम्यक् तत् तिष्ठति। अतः प्रारंभे नाम यदा माण्डव्याः आरम्भः भवति तदा तत्र महानदी इति नाम्ना सा प्रसिद्धा अस्ति। अग्रे अग्रे यदा सा गच्छति, प्रवहति, तदा सा मांडवी इति नाम्ना विख्याता भवति। अत्र वयं पर्याय शब्दान् पश्यामः चेत् आरंभे विलोमपदं भवति, अन्ते प्रसिद्धा पर्याय शब्दः अस्ति प्रथिता, विख्याता, ख्याता। विलोमपदमस्ति अप्रसिद्धा। मार्गे रगाडा नदी, खांडेपार नदी, वाळवंटी नदी, पार नदी इत्यन्याः अपि नद्यः मां सम्मिलन्ति, तेन मम प्रवाहः वर्धते। जुवारी नाम अपरा नदी मम प्रिय सखी अस्ति। मार्गे यदा मांडवी नदी अग्रे अग्रे प्रवहति तदा अन्याः अपि नद्यः मांडवीं सम्मिलन्ति। अत्र पश्यन्तु नद्याः इति न लिखितमस्ति, अत्र नद्यः इति लिखितं, यतः बहुवचनान्तरूपमस्ति नद्यः। यदि वयं नद्याः लिखामः चेत् किं भविष्यति? तर्हि षष्ठी विभक्तेः प्रथमपुरुषस्य षष्ठी विभक्तेः एकवचनस्य रूपं भविष्यति। तर्हि नद्याः न लिखामः, व्याकरणभागे एषः प्रश्नः आगच्छेत्। अतः एताः नद्यः मांडवीं सम्मिलन्ति नाम संगमः भवति। ताभिः नदीभिः सह मांडव्याः संगमः भवति। काः नद्यः चेत् रगाडा नदी, खांडेपार नदी, वाळवंटी नदी, पार नदी च। तेन मम प्रवाहः वर्धते। तेन किं भवति? प्रवाहः नाम जलस्य पात्रं यदस्ति, मांडव्याः पात्रमस्ति, जलस्तरः वर्धनं भवति, तस्मिन् वर्धनं भवति।
जुवारी नाम अपरा नदी मम प्रिय सखी अस्ति। मम नाम मांडव्याः प्रिय सखी अस्ति। का नदी मांडव्याः प्रिय सखी चेत जुवारी नदी। अत्र परीक्षामध्ये कदापि पृच्छन्ति जुवारी कस्याः प्रियसखी भवन्तः लिखन्ति चेत् मम इति तर्हि गुणम् एव प्राप्तुं वयं न शक्नुमः। यथा अस्माकम् उत्तरं किं भवेत् मांडव्याः इति एव उत्तरं भवेत्। अत्र सन्धियुक्त शब्दः अस्ति इत्यन्याः इति तथा च अन्याः। माम् इति किमस्ति चेत् माम् इति रूपम् अस्मत् सर्वनाम्नः द्वितीया एकवचनस्य रूपम् अस्ति माम्। अत्र वयं पर्याय शब्दान् अथवा विलोम शब्दान् पश्यामः चेत् मार्गः इत्यस्य पर्याय शब्दः अस्ति पन्थाः अथवा अयनम् अथवा वर्त्म। प्रवाहः नाम जलस्तरः। अपरा पर्याय शब्दः अस्ति अन्या। सखी इत्यस्य कृते पर्याय शब्दः अस्ति आलिः। प्रिया विरुद्धार्थी विलोमपदं भवति अप्रिया। एतादृशाः शब्दाः अत्र सन्ति। काः नद्यः सम्मिलन्ति इति इदानीम् एव वयं चर्चितवन्तः। यथा प्रारम्भे महानदी अग्रे गत्वा मांडवी भवति, तस्याः चित्रमस्ति प्रारम्भे एतादृशी सा दृश्यते। अनन्तरं रगाडा नदी धारबांदोडा तालुकामध्ये एषा नदी अस्ति रगाडा नदी। अनन्तरमस्ति खांडेपार नदी, खांडेपार ग्रामे अस्ति। वाळवंटी नदी साखळी ग्रामे वाळवंटी नदी अस्ति। पार नदी अस्नोडा ग्रामे पार नदी वहति। अनन्तरं जुवारी नदी अपि मांडवीं सम्मिलति। गोमंतक कर्नाटक सीमावर्तनी सह्याद्रौ मम उद्गमः। कुतः आरम्भः भवति चेत् गोमंतक कर्नाटकस्य सीमा भागे सह्याद्री पर्वते मांडव्याः उद्गमः अस्ति, उगमस्थानमस्ति। ततः अनन्तरम् अरबी सागर पर्यन्तं 77 किलोमीटर पर्यन्तं मम विस्तारः। मांडवी वदति सह्याद्रौ आरम्भः उद्गमः मांडव्याः भवति, ततः आरभ्य अरबी सागर पर्यन्तं कति किलोमीटर दीर्घा अस्ति चेत् 77 किलोमीटर पर्यन्तं दीर्घा अस्ति। सह्याद्रेः अधित्यकातः अहम् अधः वहामि। अधित्यका नाम समतल भूमिः। तस्य कृते अधित्यका इति वदामः। मराठी भाषायां पठार इति अपि शब्दः अस्ति। तर्हि गोमन्तक कर्नाटक सीमावर्तिनी सह्याद्रौ तस्याः उद्गमः अस्ति। 77 किलोमीटर पर्यन्तं तस्याः विस्तारः नाम व्यासः अस्ति। तावती सा दीर्घा अस्ति आणि सह्याद्रेः अधित्यकातः सा अधः वहति। पर्याय तथा विलोम शब्दानां विचारः कृतः चेत् अत्र विस्तारः इत्यस्य पर्याय शब्दः अस्ति व्यासः। अधः विलोमपदमस्ति उपरि। एतत् चित्रमस्ति यत्र यस्मिन् स्थाने अथवा यस्मात् स्थानात् मांडवी प्रवहति तस्य विषये एतत् चित्रमस्ति। प्रारम्भे मांडवी कथं दृश्यते तस्यापि एतं चित्रमस्ति। प्रारम्भे मम प्रवाहे मधुरं जलं विद्यते। मांडवी वदति मम प्रवाहे प्रारम्भे यदा मम आरम्भः भवति उगमस्थानं यत्र अस्ति तत्र मम प्रवाहे मधुरं जलमस्ति।
तज्जलं जनानां कृते पेयं स्नानयोग्यं च अस्ति। अत्र शब्दद्वयं च तथा च अस्ति। तज्जलं जनानां कृते पेयं तथा स्नानयोग्यमपि अस्ति। पातुम् अपि उपयोगं कुर्वन्ति तथा च स्नातुम् अपि उपयोगं कुर्वन्ति। तादृशं योग्यं तज्जलमस्ति। मम जलेन कृषिवलाः क्षेत्राणि सिञ्चन्ति येन जीवानां कृते बहुधान्यस्य फलपुष्पमूलानां च प्राप्तिः भवति। तेन सर्वत्र सुभिक्षं भवति। तेन जलेन यज्जलं मधुरमस्ति पेयं तथा च स्नानयोग्यं जलमस्ति तस्य किमर्थम् उपयोगं कुर्वन्ति जनाः चेत् कृषिवलाः नाम कृषकाः क्षेत्राणि सिञ्चन्ति। स्वस्य क्षेत्रम् अस्ति तस्य कृते जलदातुम् उपयोगं कुर्वन्ति। तेन जीवानां कृते लोकानां कृते बहूनि पुष्पाणि फलानि मूलानि च मिलन्ति तस्य प्राप्तिः भवति। तेन कारणेन सर्वत्र सुभिक्षं भवति सुकालः भवति। अत्र सन्धियुक्तशब्दः अस्ति। तत् तथा च जलं च तथा च अस्ति। एतादृशं वयं चित्रं दृष्ट्वा ज्ञातुं शक्नुमः यत् कृषकाः जलस्य कथम् उपयोगं कुर्वन्ति इति। तथा च अनन्तरं फलपुष्पाणां प्राप्तिः जनानां कृते भवति। पर्याय तथा विलोम शब्दानां विचारं कुर्मः चेत् जलम् इति पूर्वमेव उक्तं पर्यायशब्दः उदकं नीरं तोयं सलिलम् अम्बु इति अपि एकः शब्दः अस्ति। पेयं विलोमपदमस्ति अपेयं योग्यं विलोमपदमस्ति अयोग्यं। कृषिवलः पर्यायशब्दः अस्ति कृषकः। धान्यं पर्यायशब्दः अस्ति सस्यं। पुष्पं पर्यायशब्दः अस्ति कुसुमं। प्राप्तिः विलोमशब्दः अस्ति अप्राप्तिः। सुभिक्ष विलोमपदम् अस्ति दुर्भिक्षम्। किन्तु यदा अहं सागरान्तिकं प्राप्नोमि तदा शनैः शनैः मम जलं क्षारं भवति। मम क्षारं जलम् अपि जनानाम् उपयुक्तम् एव। यतः तस्मात् जनाः लवणं लभन्ते। माण्डवी नदी वदति प्रारम्भे मम प्रवाहे मधुरं जलं भवति परन्तु यदा अहं सागरान्तिकं सागरस्य अन्तिकं नाम सागरस्य समीपं गच्छामि चेत् तदा किं भवति मम जलं शनैः शनैः क्षारं नाम लवणयुक्तं भवति। मराठी भाषायां वदामः खारट, आङ्ग्लभाषायां वदामः चेत् साल्टी इति वयं वक्तुं शक्नुमः। जलं क्षारं भवति परन्तु तदपि जलं जनानां कृते उपयुक्तम् अस्ति। किमर्थं चेत् जनाः तस्मात् लवणं लभन्ते, लवणस्य निर्माणं कुर्वन्ति। अतः यथा मधुरं जलम् उपयुक्तं तथा च लवणयुक्तमपि क्षारमपि जलं जनानां कृते उपयुक्तम् एव अस्ति। अत्र सन्धियुक्तशब्दः अस्ति सागर तथा अन्तिकम् उपयुक्तं तथा च एव। सागर तथा च अन्तिकम् अत्र वयं यदि सागरः अथवा अन्तिकम् इति लिखामः चेत् तत् अयोग्यम् एव। यदि वयं सागरः तथा अन्तिकम् इति लिखामः चेत् तत् अयोग्यम्। सागरनिकटप्रदेशे मम वामतटे लवणनिर्मितिक्षेत्राणि दृश्यन्ते। सागरसंगमात् पूर्वं मम जुवारी नद्या सह मेलनं भवति। ततः अहं सागरे एकरूपतां यामि। माण्डवी वदति
सागरनिकटप्रदेशः यः अस्ति, निकटः नाम समीपस्थः प्रदेशः, अतः पर्यायशब्दः निकटं, समीपम्, अन्तिकम्। सागरस्य समीपस्थः यः प्रदेशः अस्ति तत्र वामतटे, एषः मम दक्षिणः हस्तः, एषः वामः हस्तः, तादृशः अर्थः स्वीकरणीयः। माण्डव्याः वामतटे, वामभागे तटः नाम तीरः, तत्र लवणनिर्मितक्षेत्राणि दृश्यन्ते। यत्र जनाः लवणस्य निर्माणं कुर्वन्ति तानि क्षेत्राणि वयं द्रष्टुं शक्नुमः, यस्य कृते मराठीभाषां मिठागर इति वदति। सागरसंगमात् पूर्वं सागरेण सह संगमः भवति, तस्मात् पूर्वं जुवारी नद्या सह मेलनं नाम संगमः भवति। अन्यापि एका नदी मिलति, सा अस्ति जुवारी। ततः अनन्तरं साक्षात् तदनन्तरं माण्डवी सागरे, अरबी सागरे एकरूपतां याति। अत्र या इति क्रियापदम् अस्ति, तस्य अर्थः अस्ति गच्छति। याति नाम गच्छति, यामि नाम गच्छामि। अतः अत्र माण्डवी वदति अहं यामि। तर्हि अत्र वयं पर्याय तथा विलोम शब्दान् पश्यामः चेत् सागरः पर्यायशब्दः अस्ति समुद्रः, अब्धिः रत्नाकरः, अन्तिकं पर्यायशब्दः अस्ति समीपं निकटं। शनैः विलोमपदमस्ति, उच्चैः उपयुक्तं विलोमपदमस्ति, अनुपयुक्तं। वामः विलोमपदमस्ति, दक्षिणः। क्षेत्रम्, अत्र क्षेत्रं नाम शेत् इति मराठीभाषायां वदामः। अत्र भवन्तः चित्रं द्रष्टुं शक्नुवन्ति। एतदस्ति दोनापावला अस्य स्थानस्य चित्रं। तत्र माण्डवी जुवारी एकत्रिता भवतः, तथा च लवणनिर्मितक्षेत्राणाम् एतत् चित्रमस्ति। सिकता व्यवसाय अपि मम तट्योः चलति, तेन च नैकेषां जनानाम् उदरनिर्वाहः भवति। गोमन्तके प्रचलितस्य खनिजव्यवसायस्य कृते अपि अहम् उपयुक्ता अस्मि, यतः मम प्रवाहे यान्त्रिकपोतैः खनिजवहनं क्रियते। पश्यन्तु, सिकता व्यवसायः नाम वालुका व्यवसायः, सिकता वालुका, तस्याः अपि व्यवसायः, तस्य अपि अत्र व्यवसायः भवति। कुत्र भवति? तट्योः भवति। पूर्वं वयं दृष्टवन्तः लवणनिर्मितक्षेत्राणां चित्रं वयं कुत्र द्रष्टुं शक्नुमः चेत् वामतटे एव, एकस्मिन् भागे एव। परन्तु अत्र सिकता व्यवसायः उभयत्रपि चलति, दक्षिणतटे अपि चलति, वामतटे अपि चलति। अतः तट्योः द्विवचनम् अत्र लिखितमस्ति। तेन किं भवति? नैकेषां बहूनां जनानां कृते उदरनिर्वाहः भवति, धनं मिलति, व्यवसायः मिलति। गोमन्तके प्रचलितस्य खनिजव्यवसायस्य कृते अपि माण्डवी उपयुक्ता। नाम खनिजस्य वहनं यैः क्रियते यान्त्रिकपोतैः, अतः माण्डव्याः अपि तस्य कृते उपयोगः भवति। अत्र पर्यायशब्दान् पश्यामः चेत् सिकता पर्यायशब्दः अस्ति वालुका, तथा च तटम् इति शब्दस्य पर्यायशब्दः अस्ति तटी, तटः, तीरः, वेला इति शब्दाः सन्ति। व्यवसायः पर्यायशब्दः अस्ति उद्योगः। पोतः इत्यस्य अर्थः अस्ति नौका। अत्र यान्त्रिकपोतः नाम यस्मिन् यन्त्रं भवति तस्य कृते वयं यान्त्रिकपोतः इति वदामः, बार्ज् इति वयं वदामः।
अत्र भवन्तः चित्रं द्रष्टुं शक्नुवन्ति। एषा नौका अस्ति, एषः यान्त्रिकपोतः अस्ति। एतादृशः सिकताव्यवसायः चलति। अत्र एतादृशं खनिजवहनस्य चित्रमपि वयं द्रष्टुं शक्नुमः। मम जले मत्स्यव्यवसायः अन्यतमः प्रमुखः व्यवसायः, येन जनाः प्रभूतं धनम् अर्जयन्ति। गोमन्तकस्य सृष्टिसौन्दर्यं द्रष्टुं विदेशेभ्यः नैके पर्यटकाः आगच्छन्ति। ते सर्वे मम जले स्नानस्य नौकाविहारस्य च आनन्दम् अनुभवन्ति। सा वदति माण्डवी, मम जले मत्स्यव्यवसायः अपि अन्यतमः नाम अन्यः एकः प्रमुखः व्यवसायः अस्ति। गोमन्तके मत्स्यव्यवसायः प्रसिद्धः अस्ति, सः अपि एकः प्रमुखः व्यवसायः, मुख्यः व्यवसायः अस्ति। येन कारणेन जनाः लोकाः प्रभूतं नाम विपुलं धनम् अर्जयन्ति नाम प्राप्नुवन्ति मत्स्यव्यवसायस्य कारणात्। तथा च गोमन्तकस्य सृष्टिसौन्दर्यं द्रष्टुं विदेशेभ्यः अपि पर्यटकाः आगच्छन्ति, यात्रिकाः आगच्छन्ति। किमर्थम् आगच्छन्ति? अत्र प्रसिद्धानि स्थलानि, पर्यटनस्थलानि सन्ति, विविधानि मन्दिराणि सन्ति, विविधाः सागरतटाः सन्ति। तान् द्रष्टुं पर्यटकाः गोमन्तकप्रदेशं प्रतिवर्षम् आगच्छन्ति। ते सर्वे मम जले नाम माण्डव्याः जले स्नानस्य नौकाविहारस्य च आनन्दम् अनुभवन्ति। स्नानमपि कुर्वन्ति, नौकाविहारमपि कुर्वन्ति, नौकायाम् उपविश्य भ्रमणमपि कुर्वन्ति। तं नौकाविहारम् इति वदामः। अत्र भवन्तः चित्रं द्रष्टुं शक्नुवन्ति मत्स्यव्यवसायस्य। तथा च एतादृशानि प्रसिद्धानि पर्यटनस्थलानि अपि सन्ति। तथा च एतादृशं चित्रमपि, नौकाभ्रमणस्य चित्रमपि वयं सर्वत्र द्रष्टुं शक्नुमः। पर्यायशब्दानाम् अथवा विलोमशब्दानां यदि विचारं कुर्मः चेत् मत्स्यः पर्यायशब्दः अस्ति मीनः अथवा झषः। प्रमुखः पर्यायशब्दः अस्ति मुख्यः, विलोमशब्दः अस्ति गौणः। प्रभूतं पर्यायशब्दः अस्ति विपुलं, प्रभूतं विलोमशब्दः अस्ति अल्पम् अथवा स्वल्पं। धनम् इत्यस्य पर्यायशब्दः अस्ति वित्तं, द्रविणं, लक्ष्मीः, श्रीः। सृष्टिः पर्यायशब्दः अस्ति निसर्गः। स्वदेशः विलोमपदमस्ति विदेशः, नाम अत्र विदेशः अस्ति, विलोमपदमस्ति स्वदेशः। पर्यटकः यात्रिकः इति पर्यायशब्दः अस्ति। मम गभीरे जलाशये यदा दुर्घटना भवति तदा अहम् अतीव खिन्ना भवामि। एतदपि मम खेदकारणं यत् स्वार्थपराः जनाः मम जलं प्रदूषयन्ति। माण्डवी नदी वदति मम गभीरे जलाशये यदा दुर्घटना भवति तदा सा खिन्ना नाम दुःखिता भवति। पूर्वमुक्तं तया यत् जनाः मत्स्यव्यवसायं कुर्वन्ति, खनिजवहनं कुर्वन्ति, तथा च तट्योः उपरि सिकताव्यवसायः अपि चलति इति उक्तं। परन्तु इदानीं सा वदति यदा मम जलाशये प्रवाहे दुर्घटना भवति, अपघातः भवति, तदा सा दुःखिता भवति, खिन्ना भवति। एतदपि मम खेदकारणम्। एतत् अपि सन्धियुक्तः शब्दः अस्ति। एतत् अपि नाम एषः अपि मम कृते दुःखस्य विषयः अस्ति यत् खेदकारणं, दुःखकारणं, शोककारणं, दुःखस्य कारणम् अस्ति यत् स्वार्थपराः जनाः, स्वार्थे एव यस्य मनः अस्ति तादृशाः स्वार्थपराः जनाः मम जलं प्रदूषयन्ति, मम जलस्य प्रदूषणं कुर्वन्ति।
अत्र भवन्तः द्रष्टुं चित्राणि शक्नुवन्ति एतादृशाः यदि अपघाताः भवन्ति चेत् माण्डवी दुःखिता भवति, खिन्ना भवति। गभीरे गभीरे इति यः शब्दः अस्ति तस्य अर्थः वयम् आङ्ग्लभाषायां चिन्तयामः चेत् डीप् इति वक्तुं शक्नुमः। खिन्ना विलोमपदमस्ति, आनन्दिता, सन्तुष्टा, खिन्ना पर्यायशब्दः अस्ति दुःखिता। खेदः पर्यायशब्दः अस्ति शोकः, दुःखम्। स्वार्थः विरुद्धार्थशब्दः अस्ति परार्थः। अतः अयि मानवाः लोभं त्यजत, स्वकर्तव्यपरायणाः भवत, परोपकारञ्च कुरुत, येन सर्वेषां जीवनं सुखकरं समृद्धं च भविष्यति। माण्डवी नदी अस्माकं कृते सन्देशं ददाति, वदति। किं वदति? अयि मानवाः, भोः लोकाः, जनाः, भवतां कार्यं किमस्ति चेत् लोभं त्यजत। लोभः स्वार्थः यः अस्ति मनुष्यस्य कृते यदि स्वार्थः अस्ति चेत् तस्य किमपि उपयोगः नास्ति, हानिः एव भवति। अतः लोभं त्यजत, स्वकर्तव्यपरायणाः भवत। स्वस्य दायित्वमस्ति, कर्तव्यमस्ति, तत् पूर्णं कुरुत। परायणाः भवत, तत्पराः भवत, तत् पूर्णं कुरुत। तथा च परोपकारं च कुरुत, अन्येषाम् उपरि उपकारं कुरुत। केवलं स्वार्थः एव न कर्तव्यः, परार्थः परोपकारः अपि कर्तव्यः इति माण्डवी वदति। येन कारणेन किं भविष्यति? सर्वेषां जीवनमपि सुखकरं तथा च समृद्धं भविष्यति। सर्वेपि सुखिनः भवितुं शक्नुवन्ति। अत्र वयं चित्रमपि द्रष्टुं शक्नुमः। परोपकारः नाम महत् किमपि कार्यं कर्तव्यं, सः एव परोपकारः इति न। अत्र पश्यन्तु, लघुः बालकः अस्ति, तेन वर्षासमये तस्य समीपे छत्रं नास्ति। तेन किं कृतं? तस्य मित्रमपि तेन सह अस्ति। कदलीवृक्षस्य यत् पर्णमस्ति तत् मस्तके धृत्वा स्वस्यपि संरक्षणस्य प्रयत्नः तथा च स्वस्य मित्रस्यपि संरक्षणस्य प्रयत्नः कर्तुं सः प्रयासं करोति। निश्चितरूपेण संरक्षणं भविष्यति एव इति वयं वक्तुं न शक्नुमः, परन्तु सः अपि प्रयत्नः स्तुत्यः एव। यथा श्रीप्रभु रामचन्द्रस्य यदा सेतुबन्धननिर्माणस्य कार्यं प्रचलिष्यति, यदा तस्य निर्माणं भवति स्म, तदा चिक्रोडः, आङ्ग्लभाषायां चिक्रोडः नाम स्क्विरल्, सा किं कृतवती? स्वस्य शरीरे यावती वालुका स्वीकृत्य नेतुं शक्नोमि तादृशः प्रयत्नः तया कृतः। अतः सा अपि धन्या अभवत्। तादृशः लघुप्रयत्नः अस्माभिः कर्तव्यः। यदि कः अपि पतति चेत् तम् उत्थापयितुं प्रयासः करणीयः। अत्रापि वयं चित्राणि द्रष्टुं शक्नुमः। तथा च पृथिव्याः संरक्षणस्य कृते अपि अस्माभिः प्रयत्नः करणीयः। यतः माण्डव्याः उक्तं स्वार्थपराः जनाः जलं प्रदूषयन्ति इति, अतः अस्माभिः अपि कर्तव्यमस्ति यत् जलस्य, तडागस्य, कूपस्य, कस्यापि वा भवतु, जलस्य प्रदूषणं न करणीयं यावत् शक्यम् इति अस्माकं प्रयत्नः भवेत्। उक्तं च तथा च उक्तमेव अस्ति इति माण्डवी वदति। किम् उक्तं? जीवनं स्वं परार्थाय नित्यं यच्छत मानवाः इति सन्देशम् आख्यातुं समुद्रं यान्ति निम्नगाः। अत्र किं कथितं चेत् स्वं जीवनं नाम स्वस्य जीवनं
नित्यं सततं सदा परार्थाय परेषाम् उपकाराय यच्छत ददतु मानवाः भोः जनाः भवतां जीवनं स्वस्य जीवनं नित्यं सततं परोपकारार्थम् एव भवतु न तु स्वार्थाय इति एषः एव सन्देशः दातुं निम्नगाः नद्यः सरितः तटिन्यः समुद्रं यान्ति इति सः वदति। नाम यथा नदी स्वं जीवनं परार्थाय दातुम् एव समुद्रं गत्वा मिलति, तथा एव स्वस्य जीवनमपि सदा परोपकारार्थम् एव भवतु इति सन्देशं दातुम् एव वा माण्डवी अथवा नद्यः समुद्रं यान्ति इति सः सुभाषितकारः वदति। अत्र अस्माकं कृते नूतनं क्रियापदं प्राप्तं, तदस्ति आख्यातुम्। अत्र आ इति उपसर्गः अस्ति, तथा च ख्या इति क्रियापदमस्ति, तुमन्तम् अव्ययमस्ति आख्यातुम्। तथा च सन्धियुक्तः शब्दः अस्ति सन्देशं तथा च आख्यातुम्। अत्र पर्याय तथा विलोम शब्दानां विचारं कुर्मः चेत् जीवनं विलोमपदमस्ति मरणं, परार्थः विलोमपदमस्ति स्वार्थः, नित्यं पर्याय शब्दः अस्ति सततं सर्वदा, मानवः पर्याय शब्दः अस्ति मनुष्यः, समुद्रः पर्याय शब्दः अस्ति अब्धिः रत्नाकरः। यान्ति, यान्ति पूर्वमेव उक्तं या इति क्रियापदम्, अर्थः अस्ति गच्छति याति। अत्र नद्यः बह्व्यः सन्ति, अतः निम्नगाः नद्यः, अतः यान्ति इति बहुवचनस्य एव रूपस्य उपयोगः कृतः अस्ति। अत्र अस्मिन् पाठे अस्माभिः क्रियापदद्वयं नूतनं दृष्टम्। एकमस्ति या, अन्यत् अस्ति ख्या। अत्र चित्रमस्ति यथा अस्माभिः सुभाषितं पूर्वं पठितं परोपकाराय फलन्ति वृक्षाः, एतादृशं सुभाषितमस्ति। अत्र चित्रे यथा आतपः अस्ति, परन्तु वृक्षः स्वयं आतपे तिष्ठति, परन्तु मनुष्यस्य यः यात्रिकः अस्ति तस्य उपरि परोपकारं करोति। नाम किं करोति? तस्य कृते छायां ददाति, स्वयं आतपे तिष्ठति, सः नाम परोपकारः अस्ति। तथा एव एतादृशी नदी यथा माण्डवी परोपकारं करोति, तथा च अन्याः अपि नद्यः समुद्रं यान्ति एतादृशम्। एतेन प्रकारेण अस्माभिः अस्मिन् पाठे माण्डवी नद्याः आत्मकथनं दृष्टम्। अत्र संक्षेपरूपेण यदि अस्माभिः चिन्तनीयं चेत् माण्डव्याः विषये अस्माकं कृते ज्ञानं भवति एव। व्याकरणविषये चिन्तयामः चेत् नूतनाः शब्दाः सन्ति, यथा निकटम्, अन्तिकम्, एतादृशाः शब्दाः, तथा प्रमुखाः, एतादृशाः शब्दाः सन्ति। तथा च आत्मकथनात्मकरूपेण एषः पाठः अस्ति, अतः अस्माकं निश्चयः भवेत् यत् मम कृते उत्तमपुरुषस्य सर्वेषां रूपाणां परिचयः अस्ति इति। उदाहरणार्थम् अहम्, आवां, वयम् इति स्वीकुर्मः चेत् अहं पठामि, आवां पठावः, वयं पठामः, अहम् अस्मि, आवां स्वः, वयं स्मः इति
वर्तमानकाले लट् लकारे रूपाणि तथा च लङ् लकारे कानि अहम् आसम् आवाम् आस्व वयम् आस्म एतादृशानां रूपाणां परिचयः आवश्यकः। किमर्थमिति चेत् भवन्तः पाठस्य अनुवादं सरलतया कर्तुं शक्नुवन्ति, तत्र चिन्ता न भविष्यति। यदा भवतां कृते व्याकरणे यदि प्रश्नाः पृच्छन्ति चेत् तत्र अपि अस्माकम् अवधानं भवेत्। तर्हि धन्यवादः, भवन्तः सर्वे अपि मया यत् पाठितं तत् पूर्णरूपेण ज्ञातवन्तः इति चिन्तयित्वा अहं विरमामि। धन्यवादः।